वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालां प्रति स्वागतं व्याहरामि। मम नाम रेमिल्ल वेंकटरामकृष्णशास्त्री। अहं हैदराबाद विश्वविद्यालये आचार्यत्वेन कार्यं करोमि। अस्मिन् पत्रे लघुशब्देन्दुशेखरे विसर्गसन्धौ षत्वविधीन् अधिकृत्य अद्य बोधयामि। अस्मिन् पाठे मुख्यांशाः एवं वर्तन्ते। इणशः इत्यनेन इणः परस्य विसर्गस्य षत्वं विहितम्। इदुदुपधस्य च प्रत्ययस्य इति सूत्रेण अप्रत्ययस्य विसर्गस्य षत्वं विहितम्। एवं द्विस्त्रिश्चतुरिति कृत्वोर्धे इत्यनेन सूत्रेण विसर्गस्य षत्वं विहितम्। इसुसोस्सामर्थ्ये इत्यनेन विसर्गस्य षत्वं विहितम्। एवं नित्यं समासे अनुत्तरपदस्थस्य इत्यनेन विसर्गस्य षत्वं विहितम्। एवं रीत्या षत्वविधायकसूत्राणि अस्मिन् पाठयामि। तत्रादौ इणशः इति सूत्रम्। इणः शः इति पदच्छेदः। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। सोपदादौ इत्यतः अपदादौ इत्यनुवर्तते। कुप्वोः कफ्वो च इत्यतः कुप्वोः इत्यनुवर्तते। इणः इति पञ्चम्यन्तं पदं तस्मादित्युत्तरस्य इति परिभाषया परस्य इति लभ्यते। एवञ्च इणः परस्य विसर्गस्य षकारः स्यात् अपदाद्योः कुप्वोः परयोः इति सूत्रार्थः फलति। अत्र पूर्वोक्त सोपदादौ इति सूत्रे यदुक्तं पाशकल्पककाम्येष्विति वाच्यम् अनव्ययस्येति वाच्यं काम्ये रोरेव इति वाच्यम् इति वार्तिकत्रयं तत् अत्र संबध्यते। अतः उच्चैः कल्पं दोः पाशं गीः काम्यति इत्यादौ विसर्गस्य षत्वं न भवति। अस्य सूत्रस्य उदाहरणं सर्पिष्पाशम्। एवं सर्पिष्कल्पं सर्पिष्कं सर्पिष्काम्यति इत्यादि। तत्र सर्पिस् शब्दात् पाशप्रत्यये सर्पिस् पाश इति स्थिते सकारस्य ससशिशोरुः इत्यनेन ऋत्वे रेफस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे सस्य विसर्गस्य इणः परत्वात् अनेन सूत्रेण षत्वे सर्पिष्पाशम् इति रूपं भवति। एवं रीत्या सर्पिष्कल्पं सर्पिष्कं सर्पिष्काम्यति इत्यादीनि ग्राह्यानि। अत्र अयं विशेषः इदुदुपधस्य च प्रत्ययस्य इत्यस्य असिद्धत्वात् सर्पिष्पाशम् इत्यादौ सत्वनिवृत्त्यर्थम् इदं सूत्रम्। गीष्पाशं दोष्कल्पम् इत्याद्यर्थञ्च अत्र इदुदुपधस्य च प्रत्ययस्य इत्यस्य असिद्धत्वात् सर्पिष्पाशमित्यादौ सत्वनिवृत्त्यर्थम् इदं सूत्रम्। किञ्च गीष्पाशं दोष्कल्पम् इत्याद्यर्थञ्च अत्र अनव्ययस्येति अपदादाविति काम्येरोरेवेति वाच्यम् इति च संबध्यते इत्युक्तम्। तेन उच्चैः कल्पः दोः पश्य गीः काम्यति इत्यादौ षत्वं न भवति। अत एव अत्र प्रकरणे सर्वत्र सत्वमेव विधेयम्। इणः उत्तरस्य विसर्गस्थानिकस्य सस्य अनेन षत्वम् इति भाष्योक्तपक्षान्तरं संगच्छते। भाष्ये अत्र पक्षान्तरमुक्तम्। अस्मिन् प्रकरणे सर्वत्रापि विसर्गस्थानिकस्य सस्य षत्वम् इति भाष्ये उक्तम्।
तदत्र संगच्छते। कुत इति चेत् तत्र सत्वनिवृत्त्यर्थम् इदं सूत्रमुक्तं। विसर्गस्थानिकस्य सस्य अनेन षत्वम्। अतः यत्र विसर्गस्थानिकः सकारः वर्तते तस्यैव सकारस्य अनेन सूत्रेण षत्वं भवति। तेन पुंशब्दात् पाशादिप्रत्यये तत्र मकारस्य ऋत्वे तस्य विसर्गे तादृशस्य अनेन सूत्रेण षत्वं न भवति इति ज्ञायते। विसर्गस्थानिकसस्य षत्वम् इति पक्षः कथं प्रतिपादितः भाष्ये इति चेत् एवमुच्यते। भाष्ये अत्र प्रकरणे सर्वत्र विसर्गस्थानिकस्य सस्य इणशः इत्यनेन षत्वमिति पक्षान्तरं प्रतिपादितम्। विसर्गस्थानिकस्य इत्युक्त्या पुंस्पुत्रः इत्यत्र न दोषः। तत्र सकारस्य मकारस्थानिकत्वात्। कुत इति चेत् पुं पुत्रः इत्यवस्थायां पुमःखय्यं परे इत्यनेन मकारस्य ऋत्वे ऋत्वस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे विसर्गस्य संपुङ्गानां सोवक्तव्यः इत्यनेन सत्वे पुंस्पुत्रः इति रूपं भवति। अत्र विसर्गस्य मकारस्थानिकत्वात् एतत् सूत्रेण षत्वं न भवति। अत्र सूत्रे विसर्जनीयस्य अनुवृत्त्यैव एतदर्थलाभः। अस्मिन् पक्षे अनव्ययस्य अपदादौ काम्ये रूरे वा इत्यादित्रयं न संबध्यते। तेन द्विष्कृतं दुष्काम्यति इत्यादौ षत्वसिद्धिः, गीः काम्यति इत्यादौ सकाराभावादेव न दोषः। तत्र गुरुनिगरणे इत्यस्मात् क्विपि गीर्शब्दः व्युत्पन्नः। तत्र रेफस्य विसर्गे गीः काम्यति इति भवति। तत्र सकार एव नास्ति। अतः तत्र अनेन सूत्रेण षत्वं न भवति इति न दोषः। अपदादौ इति च न संबध्यते। तेन दुष्करोति इति षत्वसिद्धिः। अत्र करोति इत्यत्र करोति इति पदं भवति। अतः ककारस्य पदादित्वं वर्तते। अतः पदादिककारे परे तत्र विसर्गस्य अनेन सूत्रेण षत्वं सिद्ध्यति इति भावः। अथ सिद्धान्तपक्षः उच्यते। विसर्गस्थानिकस्य सस्य षत्वम् इत्ययं पक्षः असङ्गत एव। कुत इति चेत् अत्र पक्षे सर्वत्र प्रकरणे सत्वस्य विधेयतया निष्कृतम् इत्यादौ इदुदुपधस्य च प्रत्ययस्य इति उत्तरसूत्रस्य इणशः इत्येतद्दृष्ट्या असिद्धत्वेन विसर्गस्थानिक सकार अभावेन षत्वं न स्यात्। तत्र निष्कृतम् इत्यत्र निर् इत्युपसर्गः। तत्र रेफः वर्तते। रेफस्य खरवसानयोर्विसर्जनीयः इति विसर्गः वर्तते। तस्य विसर्गस्य अनेन सूत्रेण षत्वम् आवश्यकं भवति। यदि विसर्गस्थानिकस्य सस्य षत्वम् इत्युच्यते अत्र सत्वाभावात् षत्वं न सिद्ध्यति। अतः विसर्गस्थानिकस्य सस्य षत्वम् इत्ययं पक्षः असङ्गतः। ननु भाष्ये निष्कृतं निष्पीतम् इत्यत्र सत्वस्य असिद्धत्वात् षत्वं न प्राप्नोति इत्याशङ्क्या नैष दोषः आचार्यप्रवृत्तिर्ज्ञापयति
न योगे योगो सिद्धः किं तर्हि प्रकरणमसिद्धम् इति समाहितं। तेन अयं पक्षः निर्दुष्टः इति तु वक्तुं न शक्यते। कुत इति चेत् प्रकरणे प्रकरणमसिद्धं न योगे योगः इति पक्षस्तु नास्त्येव, ज्ञापक असंभवात्। एतादृश अर्धज्ञापने किमपि ज्ञापकं नास्ति। एतच्च उपसर्गात् असमासेपि इत्यत्र निरूपितं भाष्ये। अतः विसर्जनीयस्य षत्वम् इति मूलोक्तपक्ष एव सिद्धान्तः। अस्मिन् पक्षे सकारशकारयोः स्वरितत्वेपि यथायोगं मण्डूकप्लुत्या सम्बन्धः इति ज्ञेयम्। अनन्तरं सूत्रम् इदुदुपधस्य च प्रत्ययस्य इति। इदुदुपधस्य च अप्रत्ययस्य इति पदच्छेदः। इत् च उत् च इदुतौ, इदुतौ उपधे यस्य तत् इदुदुपधं, तस्य इदुदुपधस्य इति बहुव्रीहिः। विसर्जनीयस्य सः इति सूत्रात् विसर्जनीयस्य इत्यनुवर्तते। इदुदुपधस्येति तद्विशेषणं। कुप्वोः कफौ च इत्यतः कुप्वोः इत्यनुवर्तते। चकारात् इणशः इत्यतः शः इत्यनुवर्तते। एवञ्च इकारोकारोपधस्य अप्रत्ययस्य विसर्गस्य शः स्यात् कुप्वोः परयोः इति सूत्रार्थः फलति। अत्र उदाहरणं निष्प्रत्यूहं दुष्कृतम् इति च। तत्र निर्प्रत्यूहम् इति स्थिते रेफस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे तस्य विसर्गस्य अनेन सूत्रेण षत्वे निष्प्रत्यूहम् इति रूपं भवति। एवमेव आविष्कृतं दुष्कृतम् इति च। अत्र विशेषः अत्र अप्रत्ययस्य इति पर्युदासः स्वीक्रियते लाघवात्। तत्र प्रत्ययभिन्नस्य इत्यर्थः। अत्रायं विशेषो उच्यते, अत्रायं विशेषः उच्यते प्रसज्य प्रतिषेधस्वीकारे, प्रसज्य प्रतिषेधस्वीकारे वाक्यभेद असमर्थसमास अंगीकार प्रयुक्त गौरवं स्यात्। तत्र इदुदुपधस्य च प्रत्ययस्य इति सूत्रे अप्रत्ययस्य इत्यत्र प्रसज्य प्रतिषेधांगीकारे, प्रसज्य प्रतिषेधांगीकारे प्रत्यये न भवति, प्रत्ययस्य न भवति इति अप्रत्ययस्य इति वक्तव्यं स्यात्। तदानीम् असमर्थसमासः भवति, किंच अर्धे वाक्यभेदोपि अंगीकर्तव्यः स्यात्। अतः वाक्यभेद असमर्थसमासांगीकार प्रयुक्तं गौरवं स्यात्। अत्र प्रत्ययपदं तत्सम्बन्धिपरं, तेन प्रत्ययसम्बन्धिभिन्नस्य इत्यर्थः। अप्रत्ययस्य इत्यत्र प्रत्ययपदं तत्सम्बन्धिपरम्, अतः प्रत्ययसम्बन्धिभिन्नस्य इत्यर्थः भवति। अत एव कविभिः कृतम् इत्यादौ न षत्वम्। अत्र भिसः विसर्गमात्रस्य प्रत्ययत्वाभावात् तथा च प्रत्ययभिन्नत्वात् षत्वापत्तिः दोषः स्यात्। स्पष्टं चेदं भाष्ये। अन्यत् वार्तिकं वर्तते अत्र एकादेशशास्त्रनिमित्तकस्य न षत्वम् इति। एकादेशशास्त्रनिमित्तकस्य विसर्गस्य षत्वं न भवति। कुत इति चेत् कस्कादिषु भ्रातुष्पुत्रशब्दपाठात्। एकादेशशास्त्र
संपन्नस्य रेफस्थानिकत्वेन विसर्जनीयस्य एकादेशशास्त्रनिमित्तकत्वं बोध्यम्। तत्र विसर्गस्य एकादेशशास्त्रनिमित्तकत्वं कथं संभवति इति चेत् तत्र भ्रातुः मातुः इत्यादौ ऋतवुत् इत्यनेन पूर्वपरयोः एकादेशतया उकारः विहितः, स च उकारः उरन् रपरः इत्यनेन रपरत्वेन भवति। तदानीम् अत्र विद्यमानः रेफः एकादेशशास्त्रनिमित्तकः भवति। तादृशरेफस्य विसर्गे सविसर्गः एकादेशशास्त्रनिमित्तकः इत्युच्यते। एवं रीत्या रेफस्थानिकत्वेन विसर्जनीयस्य एकादेशशास्त्रनिमित्तकत्वं बोध्यम् इत्युक्तम्। मातुः कृपा इत्यादौ मातृशब्दात् षष्ठ्येकवचने मातृ अस् इत्यवस्थायां ऋतवुतु इति ऋकार अकारयोः उत्वे एकादेशे तस्य रपरत्वे मातुर्स् इति जाते रात्सस्य इति सकारलोपे रेफस्य खरवसानयोर्विसर्जनीयः इति विसर्गे मातुः कृपा इत्यवस्थायाम् अत्र विसर्गस्य एकादेशशास्त्रसम्पन्न रेफस्थानिकत्वेन एकादेशशास्त्रनिमित्तकत्वात् अनेन वार्तिकेन षत्वनिषेधः स्पष्टं चेदम् अत्र सूत्रे उरन् रपरः इति सूत्रे च भाष्ये। अत्र अप्रत्ययस्य इत्यत्र प्रत्ययभिन्नसम्बन्धिनः इति तु न अर्थः। तथा चेत् अग्निः करोति इत्यादावपि विसर्गस्य प्रत्ययभिन्नसमुदायसम्बन्धित्वेन षत्वापत्तेः। तत्र अग्निशब्दात् सुप्रत्यये तस्य रेफे विसर्गे अग्निः करोति इति भवति। अत्र विसर्गस्य समुदायसम्बन्धित्वं कुतैचिदेत् समुदायरूपात् प्रातिपदिकात् सुप्रत्ययो विहितः। अतः अत्रत्यस्य विसर्गस्य प्रत्ययभिन्नसमुदायसम्बन्धित्वेन षत्वापत्तिः दोषः स्यात्। अतः प्रत्ययभिन्नसम्बन्धिनः इति अर्थः न स्वीकार्यः। प्रत्ययसम्बन्धभिन्नस्य इत्येव अर्थः स्वीकार्यः। अस्मिन् सूत्रे विद्यमान पदानां सार्धक्यमुच्यते। इत् उत् इति तपरकरणाभावे गीः करोति इत्यत्रापि षत्वापत्तिः दोषः स्यात्। तत्र विसर्गस्य पूर्वे ईकारः वर्तते। अतः तादृश इकारोपधस्य विसर्गस्य षत्वं प्राप्नोति। तपरकरणेन दीर्घ ईकारोपधस्य विसर्गस्य षत्वं न भवति। अत्र सूत्रे उपधाग्रहणं व्यर्थम्। उपधाग्रहणं न करिष्यते विदुद्भ्यां तु परं विसर्जनीयं विशेषयिष्यामः इति हयवरट् सूत्र भाष्योक्तेः। तत्र इदुदुपधस्य च प्रत्ययस्य इति सूत्रे उपधाग्रहणं मास्तु। इदुद्भ्यां परस्य विसर्जनीयस्य षत्वं स्यात् चेतावन्मात्रेणैव इष्टसिद्धेः उपधाग्रहणं व्यर्थम् इति हयवरट् भाष्य सारांशः भवति। अनन्तरं सूत्रं द्विस्त्रिश्चतुरिति कृत्वोर्धे द्विः त्रिः चतुः इति
कृत्वोर्धे इति पदच्छेदः। द्विः त्रिः चतुः इति कृत्वोर्धे इति पदच्छेदः। इति करणानन्तरं शब्दानाम् इति शेषः। नाम द्विः त्रिः चतुः इति शब्दानाम् इत्यर्थः। विसर्जनीयस्य सः इति सूत्रात् विसर्जनीयस्य इत्यनुवर्तते। कुप्वोः कफ्वौ च इत्यतः कुप्वोः इत्यनुवर्तते। तिरसोऽन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इत्यनुवर्तते। इणशः इति सूत्रम् अनुवर्तते। संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुचु इति कृत्वसुचः अर्थः कृत्वोर्थः इत्यत्र व्यवहृतः। एवञ्च कृत्वोर्धे वर्तमानानां द्विः त्रिः चतुः इति शब्दानां विसर्जनीयस्य षकारो वा स्यात् इति सूत्रार्थः फलति। अत्र उदाहरणं द्विष्करोति द्विःकरोति इति। तत्र द्विस् करोति सकारस्य ससजुषोरुः इति ऋत्वं, रेफस्य खरवसानयोर्विसर्जनीयः इति विसर्गः। तस्य विसर्गस्य अनेन सूत्रेण षत्वे द्विष्करोति इति रूपं। षत्व वैकल्पिकत्वात् षत्वाभावपक्षे द्विःकरोति इत्येव। अत्र कृत्वोर्धे इति न विसर्गविशेषणं चतुःशब्दे असंभवात्। द्विस्त्रिश्चतुरिति कृत्वोर्धे तत्र द्विः त्रिः इत्युभयत्रापि विसर्गस्य कृत्वोर्धत्वं विद्यते, परन्तु चतुःशब्द विसर्गस्य तु तादृश अर्थः नास्ति। अतः कृत्वोर्धे वर्तमानानां द्विस्त्रिः चतुः इत्यादीनाम् इत्येव अर्थः, न तु कृत्वोर्धशब्दः विसर्गेण विशेष्यते। तादृशकृत्वोर्धस्य चतुःशब्द विसर्गे असंभवात्, किन्तु द्विरादीनामेव कृत्वोर्धे इत्यस्य सम्बन्धः। क्वचित् उपात्त विशेष्य सत्वेपि शब्दरूपविशेष्यमादाय तदन्तविधिद्वयम् इति इसुसोरिति सूत्रे वक्ष्यमाणरीत्या शुचः इति सूत्रयितुम् उचितम्। क्वचित् उपात्त विशेष्य सत्वेपि शब्दरूपविशेष्यमादाय तदन्तविधिद्वयम् इति इसुसोरिति सूत्रे वक्ष्यमाणरीत्या अत्र शुचः इति सूत्रयितुम् उचितम्। तदानीं सुजन्तान्तस्य पदस्य इत्यर्थात् इष्टसिद्धिः भवति। तथा च परमद्विष्करोति इत्यादावपि अनेन वैकल्पिकषत्वसिद्धिः भवति। सूत्रे द्विस्त्रिश्चतुरिति कृत्वोर्धे इत्यनेन केवलं तत्र निर्दिष्टानामेव शब्दानां विसर्गस्य षत्वं प्रवर्तते। यदि शुचः इति सूत्रं क्रियते तदा सुजन्तस्य सुजन्तान्तस्य पदस्य अपि विसर्गस्य षत्वं सिद्ध्यति। तेन परमद्विष्करोति
इत्यादावपि वैकल्पिकषत्वसिद्धिः भवति। अन्यथा तत्र षत्वं न सिद्ध्येत्। अत्र चतुष्शब्दषत्वविचारः इदानीं क्रियते। कृत्वोर्धे इत्यभावे चतुष्कपालः इत्यत्र वैकल्पिकषत्वापत्तिः। तत्र इदुदुपधस्येति नित्यं शः, चतुष्कपालः इत्यत्र चतुर्शब्दः रेफस्य खरवसानयोर्विसर्जनीयः इति विसर्गः, तस्य विसर्गस्य इदुदुपधस्य च प्रत्ययस्य इति सूत्रेण नित्यं षत्वे चतुष्कपालः इति रूपं सिद्ध्यति। यदि अस्मिन् सूत्रे कृत्वोर्धे इति नास्ति तदा चतुष्शब्दे विद्यमानस्य विसर्गस्य अनेन सूत्रेण वैकल्पिकषत्वं प्राप्नोति। चतुष्शब्दः अव्युत्पन्नः इति अप्रत्ययस्य इति पर्युदासो न। इदुदुपधस्य च प्रत्ययस्य इति सूत्रे अप्रत्ययस्य इत्युक्तं, तेन प्रत्ययसम्बन्धिभिन्नस्य एव विसर्गस्य षत्वं भवति। चतुष्शब्दः अव्युत्पन्नः इत्युक्तत्वात् तत्र विद्यमानस्य विसर्गस्य प्रत्ययसम्बन्धित्वाभावात् इदुदुपधस्य इत्यनेन नित्यं षत्वं भवति। नित्यषत्वयोग्यस्थले अनेन सूत्रेण वैकल्पिकषत्वापत्तिः दोषः स्यात्। अतः कृत्वोर्धे इत्यावश्यकम्। अतएव चतुष्पाद्भ्यो ढै इत्यादि निर्देशाः संगच्छन्ते। चतुष्पञ्चाशत् इत्यत्रापि षत्वं भवत्येव। ननु इदुदुपधस्य यस्य यो विसर्गः इति हयवरटसूत्रभाष्योक्तेः अत्र पुनः वदामि। ननु इदुदुपधस्य सस्य यो विसर्गः इति हयवरटसूत्रभाष्योक्तेः अत्र सस्य अभावात् कथं षत्वम् इति चेत् एवमुच्यते। विसर्गस्य वर्णसमाम्नाये पाठाभावेन अनल्त्वात् उपधात्वा संभवात् तस्थानि निमित्तम् उपधात्वं ग्राह्यम् इति भाष्यतात्पर्यात्। तत्र अलोन्त्यात् पूर्व उपधा इति सूत्रेण अन्त्यादरः पूर्वो वर्णः उपधासंज्ञः स्यात् इत्युक्तत्वात् अलः एव उपधात्वं भवति। वर्णसमाम्नाये विसर्गस्य पाठाभावेन तस्य अल्त्वमेव न संभवति। यदि अल्त्वं न संभवति तस्य उपधात्वं न संभवति। अतः इदुदुपधस्य विसर्गस्य इति वक्तुं न शक्यते। इति चेत् तत्र भाष्योक्तेः तात्पर्यम् एवं वर्ण्यते। तत्स्थानि निमित्तम् उपधात्वं नाम विसर्गस्थानि निमित्तम् उपधात्वम् अत्र ग्राह्यम्। विसर्गस्य वर्णसमाम्नाये पाठाभावेपि
विसर्गस्य स्थानिनः रेफस्य वर्णसमाम्नाये पाठात् अल्त्वात् तन्निमित्तम् उपधात्वम् अत्र विसर्गस्य संभवत्येव इति भाष्यतात्पर्यम्। तथा च सस्येति रेफस्यापि उपलक्षणमिति भावः। अतः अत्र सत्वाभावेपि सकारेण रेफोपि संगृह्यते। अतः रेफस्यापि उपलक्षणमित्युक्तत्वात् अत्र विसर्गस्य रेफस्थानिकत्वात् रेफस्थानिकस्य विसर्गस्यापि अनेन षत्वं भवत्येव। रेफस्थानिकविसर्गस्यापि षत्व अंगीकारादेव समस्सुटी इति सूत्रभाष्ये संपुंगानाम् इत्यनेन रुविधिरेव अस्तु इत्याशंक्य पुंस्कामा इत्यत्र षत्वापादनं संगच्छते। अन्यथा तस्य सस्थानिकत्वाभावात् षत्वप्राप्तिरेव नेति तदसंगितिः स्पष्टैव। तत्र पुंस्कामा इत्यत्र पुं शब्दस्य पुमः कय्यंपरे इत्यनेन मकारस्य ऋत्वे तस्य रेफस्य खरवसानयोः इत्यनेन विसर्गे संपुंगानाम् इति सत्वे पुंस्कामा इति रूपं भवति। तत्र मकारस्य ऋत्वं विहितं, ऋत्वस्य स्थाने विसर्गः, विसर्गस्थाने षत्वं। तत्र विसर्गस्य सकारस्थानिकत्वमेव नास्ति। यदि सकारस्थानिकत्वमेव नास्ति तदानीं षत्वप्राप्तिरेव नास्ति। तदानीं षत्वापादनं कथं संगच्छते? अतः रेफस्थानिकविसर्गस्यापि षत्वमनेन भवति इति अंगीकर्तव्यम्। अन्यथा भाष्योक्तौ विसर्गस्य पुंस्कामा इत्यत्र विसर्गस्य सस्थानिकत्वाभावात् षत्वप्राप्तिरेव न इति तदापादनम् असंगतिः स्यात्। ननु अस्मिन् सूत्रे कृत्वोर्धे इत्येव सूत्रमस्तु। द्विस्त्रिश्चतुरिति व्यर्थमेव। तथा च कृत्वोर्धे विद्यमानस्य पदस्य इदुदुपधस्य यो विसर्गः तस्य शः इत्यर्थात् पंचकृत्वः करोति इत्यादौ न दोषः, चतुष्करोति इत्यादौ न व्याप्तिः। अतः कृत्वोर्धे इत्येव सूत्रमस्तु। द्विस्त्रिश्चतुरिति ग्रहणं व्यर्थमेव इत्याक्षेपः। इति चेत् न अत्र समाधानमेवमुच्यते। कृत्वोर्धे इत्यस्य असिद्धत्वेन चतुष्शब्दे इदुदुपधस्येति नित्यषत्वापत्तेः। अत्र द्विस्त्रिश्चतुरिति पदानां ग्रहणाभावे कृत्वोर्धे चेव सूत्रं भवति। तत्र पूर्वत्रासिद्धम् इत्यनेन इदुदुपधस्य इति दृष्ट्या कृत्वोर्धे इति सूत्रस्य असिद्धत्वात् इदुदुपधस्य च प्रत्ययस्य इत्यनेन चतुष्शब्दे नित्यमेव षत्वप्राप्तिः स्यात्। द्विस्त्रिश्चतुरिति ग्रहणे तु तत्र चतुर्ग्रहणसामर्थ्यात् इदुदुपधस्य इति सूत्रं बाध्यते। अनेन सूत्रेण वैकल्पिक षत्वसिद्धिः भवति।
ननु प्रकरणे प्रकरणमसिद्धम् इति पक्षे योगस्य असिद्धत्वाभावेन नायं दोषः इति चेत् तदपि न। तत्पक्षस्य उपसर्गादसमासेपि इति सूत्रे कय्यटे पूर्वपदात् संज्ञायाम् अगः इति सूत्रे भाष्ये च दूषितत्वात्। अन्ततः प्रकरणे प्रकरणमसिद्धम् इति पक्ष एव नास्ति, तस्य ज्ञापकासम्भवात् इति पूर्वमेवोक्तम्। किञ्च पूर्वत्रासिद्धम् इत्यत्र पूर्वशब्देन प्रकरणग्रहणे अव्यवहितप्रकरणे एव त्रिपाद्याः असिद्धत्वं स्यात्, न सम्पूर्णसपादसप्ताध्याय्याम्। अयमपि अन्यः दोषः भवति। किञ्च पूर्वत्रासिद्धमित्यस्य अधिकारत्वात् प्रतिसूत्रम् उपस्थित्य प्रतियोगम् असिद्धत्वं दुर्वारम्। तत्र पूर्वत्रासिद्धम् इति शास्त्रं प्रतिसूत्रं प्रवर्तते, अतः अनेन सूत्रेण प्रतियोगम् असिद्धत्वं बोध्यते, तच्च वारयितुं न शक्यते। अतः प्रकरणे प्रकरणम् असिद्धम् इति पक्ष एव नास्ति। स पक्षः भाष्यकय्यटयोः दूषितः। एवञ्च द्विस्त्रिश्चतुरिति वक्तव्यमेव भवति। एवं द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति यथायोगमेव साधु। अनन्तरं इसुसोः सामर्थ्ये, इसुसोः सामर्थ्ये इति पदच्छेदः विसर्जनीयस्य सः इत्यतः विसर्जनीयस्येति, इणशः इत्यतः शः इति, कुप्वोः कप्वौ च इत्यतः कुप्वोरिति, तिरसोऽन्यतरस्याम् इत्यतः अन्यतरस्याम् इति च अनुवर्तते। एवञ्च इसुसोः विसर्गस्य शः वा स्यात् कुप्वोः परयोः इत्यर्थः। उदाहरणं सर्पिः करोति। अत्र सर्पिस् शब्दे सकारस्य ससशिशोरुः इत्यनेन ऋत्वं, तस्य रेफस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः। तदानीं तस्य विसर्गस्य इस्सोः सामर्थ्ये इत्यनेन सूत्रेण षत्वे सर्पिष् करोति इति रूपं भवति। षत्वाभावपक्षे सर्पिः करोति इत्यपि भवति। एवं रीत्या धनुः करोति, धनुष्करोति इत्यपि। अत्र अयं विशेषः इसुसोः प्रातिपदिक अवयवयोः एव ग्रहणं। नाम क्वचित् प्रत्ययावयवयोः इसुसोः अपि सम्भवात्, अत्र प्रातिपदिक अवयवयोः इसुसोरेव ग्रहणम् इति प्रतिपादयति। अत्र इसुसोः प्रातिपदिक अवयवयोरेव ग्रहणं। तेन पेचुः काष्ठैः, सख्युः पाकः, कविभिः कृतम् इत्यादौ न षत्वम्। तत्र पपाचा पेचतुः पेचुः, तत्र पचधातोः लिटि प्रथमपुरुष बहुवचने परस्मैपदानां नलतुसु स्थलसु स नल्वमाः इत्यनेन झिप्रत्यये स्थाने उस् आदेशः भवति। अतः पेचुः इत्यत्र उस् इति प्रत्ययावयवः न तु प्रातिपदिकावयवः। एवं सख्युः इत्यत्र सखिशब्दात् पंचमी एकवचने ख्यत्यात् परस्य इत्यनेन उत्वे
सख्युस् इति भवति, तत्र उस् इति प्रत्ययावयवः भवति। एवं कविभिः कृतम् इत्यत्र भिस् प्रत्ययः तत्र विद्यमानस्य इस् इत्यस्य प्रत्ययावयवत्वं भवति। एवं रीत्या अत्र विद्यमानयोः इसुसोः प्रत्ययावयवत्वात् तत्र अनेन सूत्रेण षत्वं न भवति। न चात्र लक्षणप्रतिपदोक्तपरिभाषया अर्थवद्ग्रहणपरिभाषया वा निर्वाहः उणादयो अव्युत्पन्नानि प्रातिपदिकानि इति अव्युत्पत्तिपक्षस्य सिद्धान्तितत्वात्। तत्र लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया वा अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषया वा निर्वोढुं न शक्यः। कुत इति चेत् तत्र लाक्षणिकत्व प्रतिपदोक्तत्व विभागः कर्तुम् अशक्यः। कुत इति चेत् उणादीनाम् अव्युत्पन्नत्वेन सिद्धान्तितत्वात्। यदि व्युत्पन्नः स्यात् तदानीम् इदं प्रातिपदिकम् अयं प्रत्ययः अयं प्रत्ययावयवः अयं प्रातिपदिकावयवः इति विविच्य वक्तुं शक्येत। उणादीनाम् अव्युत्पन्नत्व सिद्धान्तेन तत्र लक्षणप्रतिपदोक्तपरिभाषया वा एवम् अर्थवद्ग्रहणपरिभाषया वा निर्वोढुं न शक्यते। नित्यं समासे अनुत्तरपदस्थस्य इति सूत्रोदाहरणे समासविषये अनुत्तरपदस्थस्य इसुसोर्विसर्गस्य षत्वं विधीयते। उत्तरपदस्थस्य विसर्गस्य इसुसु अन्त प्रातिपदिक अवयव इसुस्सम्बन्धिन एव संभवात् अनुत्तरपदस्येति पर्युदासेन तद्भिन्न तत्सदृशस्यैव ग्राह्यतया इहापि इसुसन्त प्रातिपदिकावयव इसुस्सम्बन्धिन एव विसर्गस्य ग्रहणमिति अर्थात् सिद्ध्यति। किंच तिङ्भिन्न इसा साहचर्यात् उस् तिङ्भिन्नः स्वीक्रियते। सुभवयव भिन्न प्रातिपदिक उसा साहचर्यात् इसपि तथैवेति परस्पर साहचर्यात् प्रातिपदिकार्ध अवयवयोरेव ग्रहणं पदस्य इत्यधिकारात् इसुसन्त पदावयव विसर्गस्य इत्यर्थः। एवञ्च इसुसोः प्रातिपदिक अवयवयोः एव ग्रहणम् इति सिद्धान्तः। परमसर्पिष्करोति ननु प्रत्ययग्रहणपरिभाषया तदादि तदन्तस्यैव ग्रहणात् परमसर्पिष्करोति इत्यादौ षत्वानापत्तिः। अवयवस्य सर्पिस् इत्यस्य इसन्त तदादित्वेपि तस्य उत्तरपदत्वे चापदादिविधौ प्रतिषेधः इति प्रत्ययलक्षणप्रतिषेधात् पदत्वाभावात् इति चेत् उच्यते। अत्र एवं समाधानम् उच्यते। अनुत्तरपदस्थस्य इति निषेधेन क्वचित् उपात्तविशेष्यसत्त्वेपि शब्दरूपं विशेष्यमादाय तदन्तविधिज्ञापनेन शब्दरूपं विशेष्यमादाय प्रत्ययग्रहणपरिभाषया लब्ध तदन्तार्थकस्य इसुसन्तस्य पदविशेषणतया तदन्तविधौ इसुसन्तान्तस्य इत्यर्थेन अदोषात्। तत्र प्रत्ययग्रहणे तदन्तस्यापि ग्रहणम् इति परिभाषया तदन्तविधिर्लभ्यते। तदानीं
इसुसन्तस्य इत्यर्थः लभ्यते। अनन्तरं पदविशेषणतया पुनः तदन्तविधिर्भवति। तदानीं इसुसन्तान्तस्य इत्यर्थः लभ्यते। एवं इसुसन्तान्तस्य इत्यर्थस्वीकारात् परमसर्पिष्करोति इत्यत्र षत्वसिद्धिर्भवति। अन्यथा पूर्वोक्तरीत्या इसुसन्तोत्तरपदस्य पदत्वाभावेन तदवयवस्य विसर्गस्य षत्वाप्राप्तौ तद्वारणाय कृतम् अनुत्तरपदस्थस्य इति व्यर्थं स्यात्। तत्र अनुत्तरपदस्थस्य इति उत्तरपदस्थस्य विसर्गस्य षत्व अप्राप्त्यर्थम् अनुत्तरपदस्थस्य इत्युक्तम्। यदि पूर्वोक्तरीत्या तत्र परमसर्पिष्करोति इत्यत्र सर्पिष् शब्दस्य उत्तरपदत्वात् तस्थस्य विसर्गस्य अनुत्तरपदस्थस्य इत्यनेन निषेधः भवति। यदिदानीम् इसुसन्तान्तस्य इत्यर्थः स्वीक्रियते तदानीम् अत्र षत्वप्राप्तौ अनुत्तरपदस्थस्येति स्वीकरणं सार्थकं स्यात्। अतएव वनोरचा इत्यादौ न दोषः। अत्र विपेक्षारूपं सामर्थ्यं स्वीक्रियते। तेन तिष्ठतु सर्पिः पिबत्वमुदकम् इत्यत्र न षत्वं, किञ्च ब्राह्मणस्य सर्पिष्करोति इत्यादौ सापेक्षत्वेन असामर्थ्यं नाशङ्कनीयं। सापेक्षमसवर्धवदित्यस्य एकार्थीभावसामर्थ्यविषयत्वात् अधात्वभीतं समानाधिकरणम् असवर्धवतीत्युक्तेः सर्पिः कालकम् इत्यादौ न षत्वम्। अधात्वभीतम् इत्युक्तेः सर्पिष्पीयते इत्यत्र षत्वसिद्धिः। धातुसहचरित प्रत्ययाभिहित अर्थेन समानाधिकरणम् असमर्थवत् न इति तदर्थः। अत्र एकार्थीभावसामर्थ्यग्रहणे परमसर्पिष्कुण्डिका इत्यादौ समासे षत्वविकल्पापत्तिः। अनुत्तरपदस्थस्य इति निषेधात् नित्यं समासे इति सूत्रम् अत्र न प्रवर्तते। अत्र नागेशाशयः सर्पिरादिकम् अव्युत्पन्नं प्रातिपदिकं पाणिनेः उणादिषु अव्युत्पत्तिपक्ष एवेति आयनेयीनीयः फडगजगां प्रत्ययादीनाम् इति सूत्रे भाष्ये सिद्धान्तितत्वात्। तत्र हि शङ्खः इत्यादौ ईनाद्यादेशान् आशङ्क्य उणादीनां प्रतिषेधो वक्तव्यः। प्रातिपदिकविज्ञानाच्च भगवतः पाणिनेः सिद्धम् इत्युक्तम्। अतः अव्युत्पत्तिपक्षे प्रकृतिप्रत्ययविभाग अभावात् अयामान्ताल्वाय्येत्विष्णुषु इति सूत्रं व्याकरणान्तररीत्यैव सर्वनामस्थानमिति महासंज्ञावतु। अतएव भाष्ये उणादयो अव्युत्पन्नानि इत्येवोक्तं, न तु अनेकार्धा अपि धातवः इतिवत् अव्युत्पन्नान्यपि इति नोक्तम्। अव्युत्पन्नान्यपि इत्युक्तम्। एवं सति इदुदुपधस्येति नित्यं षत्वे प्राप्ते अनेन विकल्पः क्रियते। अव्युत्पन्नत्वेन प्रत्ययग्रहणाभावात् प्रत्ययग्रहणपरिभाषानुपस्थितेः परमसर्पिष्करोति इत्यादौ षत्वविकल्पः सिद्धः। तथा च नित्यं समासे इति सूत्रम् अनुत्तरपदस्थस्येति परिषेधार्थमेव। नित्यग्रहणं न कर्तव्यमेव। समासे नित्यषत्वस्य इदुदुपधस्य इत्येव सिद्धेः। अत्र पक्षे आदेशप्रत्ययत्वाभावात् सर्पिषा युजुषा इत्यादौ षत्वं
क्वचिदन्यदेव इत्यर्थकात् बहुलग्रहणात् ज्ञेयम् इति स्पष्टं भाष्ये। नित्यं समासे अनुत्तरपदस्थस्य नित्यं समासे अनुत्तरपदस्थस्य इति पदच्छेदः इसुसोरिति कुप्वोरिति विसर्जनीयस्येति च अनुवर्तते। एवञ्च इसुसोः विसर्गस्य अनुत्तरपदस्थस्य समासे नित्यं शः स्यात् कुप्वोः परयोः इत्यर्थः। उदाहरणं सर्पिष्कुण्डिका। कष्कादिषु सर्पिष्कुण्डिका शब्दपाठप्रयोजनमुच्यते। नन्वनेनैव सूत्रेण सर्पिष्कुण्डिका इत्यत्र षत्वे सिद्धे कष्कादिषु सर्पिष्कुण्डिका शब्दपाठः व्यर्थः इति चेत् न। असमासे विपेक्षा विरहेपि षत्वार्धत्वात् विपेक्षायां तु नित्यार्धत्वाच्च। तेन च आनय सर्पिष्कुण्डिका तिष्ठति इत्यत्र इदं सर्पिष्कुण्डिकायाः इत्यादौ च षत्वसिद्धिः। इदुदुपधस्य च अप्रत्ययस्य इति सूत्रे अप्रत्ययस्य इत्यस्य प्रत्ययभिन्नविसर्गस्य इत्यर्थं व्याचक्षाणानां व्याख्यादर्शकृतां मते अव्यपेक्षायाम् आनय सर्पिष्कुण्डिका तिष्ठति इत्यत्र इदुदुपधस्य इत्यनेनैव षत्वसिद्धेः विपेक्षायां नित्यार्थः कस्कादिपाठः इति भावः। प्रत्ययसम्बन्धिभिन्नविसर्गस्य इति पक्षे कयटाद्युक्तरीत्या विसुसन्तविषये व्युत्पत्तिपक्ष एव आश्रयणीयः इत्यभिप्रायेण असमासे विपेक्षा विरहेपि षत्वार्थः कस्कादिपाठः इत्युक्तम्। एवं पक्षद्वयेपि कस्कादिषु सर्पिष्कुण्डिका शब्दपाठः सार्धक एवेति भावः। अस्मिन् पाठे सर्वाण्यपि सूत्राणि षत्वविधायकानि बोधितानि। तत्रादौ इणशः इत्यनेन इणः परस्य विसर्गस्य षत्वमुक्तम्। अनन्तरम् इदुदुपधस्य च प्रत्ययस्य इत्यनेन षत्वं विहितं। तदनन्तरम् इसुसोः सामर्थ्ये इत्यनेन इसुसोः सामर्थ्ये इसुसोः विसर्गस्य षत्वं प्रतिपादितम्। एवं द्विस्त्रिश्चतुर्थी कृत्वोर्धे इति सूत्रेण कृत्वोर्धक शब्दानां इस् उस् चतुर् इत्यादीनां विसर्गस्य षत्वं विहितम्। एवं रीत्या अस्मिन् पाठे षत्वविधानं विस्तृतया अस्माभिः ज्ञातः इति शुभं भूयात्।